ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमाहात्म्यम् अथ पञ्चमोऽध्यायः। सूत उवाच पितर्युपरते तेन जननी ताडिदा भृशम् क्व वित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत् इति तद्वाक्यसन्त्रासात् जनन्या पुत्रदुःखदः कूपे पातकृतो रात्रौ तेन सा निधनं गता गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः दुन्दुकारी अन्यवधूवृदः अत्युग्रकर्मकर्ता च तत्पोषणविमूढधीः एकदा कुलडास्तास्तु भूषण तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततश्च संहृत्य वित्तं वेश्म पुनर्गतः ताभ्यो यच्छत्सु वस्त्राणि भूषणानि कियन्ति च बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यसौ नित्यम् अधो राजा गृहीष्यति वित्तं हृत्वा पुनश्चैवं मारयिष्यति निश्चितम् अधोऽर्थगुप्तये गूढम् अस्माभिः किं न हन्यते निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् इति ता निश्चयं कृत्वा सुप्तं सम्बध्य रश्मिभिः पाशं कण्ठे निधायास्य तन्मृत्युमुपचक्रमुः त्वरिदं न ममारासौ चिन्तायुक्तास्तदा भवन् तप्ताङ्गारसमूहांश्च तन्मुखे हि विचिक्षिपुः अग्निज्वालातिदुःखेन व्याकुलो निधनं गतः तं देहं मुमुचुर्गर्ते प्रायसाहसिगा स्त्रियः न ज्ञातं तद्रहस्यं तु केनापीदं तथैव च लोकै पृष्टा वदन्ति स्म दूरं यादप्रियो हि नः आगमिष्यति वर्षेऽस्मिन् वित्तलोभो विकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानां करयेद्बुधः विश्वासे यदि स्थितो मूढः स दुःखै परिभूयते सुधामयं वजो यासां कामिनां रसवर्धनं हृदयं क्षुरधाराभं प्रियको नाम योषितां संहृत्य वित्तं ता यादाकुलडा बहुर्भर्तृकाः धुन्धुकारी बभूवाध महान् प्रेतकुकर्मतः वात्यारूपधरो नित्यं धावन् दश दिशोऽन्तरं शीतातपपरि क्लिष्टो निराहारपिपासितः न लेभे शरणं क्वापि हा दैवेदि मुहुर्वदन् कियत्कालेन गोकर्णो मृदं लोगादबुध्यत अनाथं तं विदित्वैव गया श्राद्धमजीकरत् यस्मिन् तीर्थे तु या संयाति तत्र शार्धमवर्तयद् एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ गृहाङ्गणे स्वप्तुम् आगतो लक्षितः परैः तत्र सुप्तं स विज्ञाय धुन्धुकारी स्वबान्धवं निशीथे दर्शयामास महारौद्रतरं वपुः सकृन्मेष सकृद्धर्स्ति सकृच्च महिषोऽभवत् सकृदिन्द्र सकृच्चाग्नि पुनश्च पुरुषोद्भवत् वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गदिगः कोऽपि निश्चित्याथ तमब्रवीत् गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामिमां किं वां प्रेतपिशाचो वा राक्षसोऽसीति संसक्रः सूत उवाच एवं पृष्ट तदा तेन रुरोधो चै पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः तदोञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयद्
तत्सेकः पापोऽसौ प्रवक्तुमुपचक्रमे। प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि दुन्दुकारीति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशिदं मया कर्मणो नास्ति सख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसगः सोऽहं स्त्रीभिर्दुःखेन मारितः अदप्रेदत्वमापन्नो दुर्दशां च वहाम्यहम् वाताहारेण जीवामि दैवाधीनफलोदयात् अहो बन्धो कृपा सिन्धो भ्रातर्मामाशु मोचय गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमदाब्रवीत् गोकर्ण उवाच त्वदर्थं तु गया पिण्डो मया दत्तो विधानदः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत् गया श्राद्धानमुक्तिश्चेत् उपायो नापरस्त्विहः किं विधेयं मया प्रेत तत्त्वं वद सविस्तरम् प्रेत उवाच गया श्राद्धशतेनापि मुक्तिर्मे न भविष्यति उपायमपरं किञ्चित् त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः शतश्राद्धैर्न मुक्तिश्चेत् साध्यं मोचनं तव इदानीं तु निजं स्थानम् अधिष्ठप्रेतनिर्भयः त्वन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च दुन्दुकारी निजस्थानं तेनादिष्टस्तदो गतः गोकर्ण चिन्तयामास तां रात्रिं न तदद्यगाद् प्रातस्तमागतं दृष्ट्वा लोका प्रीत्या समागताः तत्सर्वं कथितं तेन यज्जातं च यथा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान् तद सर्वे सूर्यवाक्यं तन्मुक्तौ स्थापितं परं गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकम् तच्छ्रुत्वा दूरदः सूर्यः सुरमित्यम्प्यभाषत श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु इति सूर्यवचः सर्वैद् धर्मरूपं तु विश्रुतं सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामाजनाय युः पङ्क्वन्दवृद्धमन्दाश्च ते विपापक्षयाय वै समाजस्तु महान् जातो देवविस्मयकारकः यदैवासनमास्थाय गोकर्णो कथयत् कथां सप्रेतोऽपि तदा यातः स्थानं पश्यन्निदस्ततः सप्तग्रन्थियुतं तदा पश्यत्कीचमुचित्रिदं तन्मूलच्छिद्रमाविश्य श्रवणार्थं स्थितो ह्यसौ वातरूपी स्थितं कर्तुम् अशक्तो वंशमाविशद वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथमस्कन्द ततः स्पष्टम् आख्यानं धेनुजोकरोत् दिनान्ते रक्षिता गाथा तदा चित्रं बभूवः वैशैकग्रन्थिभेदोऽभूत् शब्दं पश्यतां सतां द्वितीये तदा सायं द्वितीयग्रन्थिविभेदनम् तृतीये तदा सायं तृतीयग्रन्थिभेदनम् एवं सप्तदिनैश्चैव सप्तग्रन्थिविभेदनम् कृत्वा सद्वादशस्कन्धश्रवणात् प्रेततां जहौ दिव्यरूपधरो जातस्तुलसीदाममण्डितः पीतवासा घनश्यामो मुकुडीकुण्टलान्वितः ननाम भ्रातरं सद्यो गोकर्णमिति चाब्रवीत् त्वहायं मोचितो बन्धो कृपया प्रेतकश्मलात् धन्या भागवती वार्ता प्रेतपीडा विनाशिनी सप्ताहोऽपि तदा धन्य कृष्णलोकः फलप्रदः कम्बन्धे सर्वपापानि सप्ताहश्रवणे स्थिते अस्माकं प्रलयं सद्यः कथा चेयं करिष्यति
आर्द्रं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिकृतं श्रवणं विदकेत् पावं पावगसमिधो यथा अस्मिन् वै भारते वर्षे सूरिभिर्देव संसदि अकथाश्राविणां पुंसां निष्फलं जन्म कीर्तिदम् किं मोहितो जक्षितेन सुपुष्टेन बलीयसा अध्रुवेण शरीरेण शुकशास्त्रकथां विना अस्ति स्तम्भं स्नायुबद्धं मांसशोणितलेपितं चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरीयशोः जराशोकविपाकार्तं रोगमन्दिरमातुरं दुष्पूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं कृमिविड्भस्मसञ्जातं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतोऽयं साधयेत् न हि यत्प्रातसंस्कृतं चान्यं सायं तच्च विनश्यति तदीयरससम्पुष्टे काये का नाम नित्यता सप्ताहश्रवणात् लोके प्राप्यते निकटे हरिः अदो दोषनिवृत्त्यर्थम् आत्मदेव हि साधनम् बुद्बुदा इव तोयेषु मशका इव जन्तुषु जायन्ते मरणायैव तथा श्रवणवर्जिताः जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किमु तदा चित्तग्रन्थिभेदकदाश्रवात् भिद्यते हृदयग्रन्थिच्छिन्द्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि सप्ताहश्रवणे कृते संसारकर्दमालेप प्रक्षालनपडीयसि कथा तीर्थे स्थिते चित्ते मुक्तिरेव बुधैः स्मृता एवं ब्रुवति वै तस्मिन् विमानमागममत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरद्दीप्तिमण्डलम् सर्वेषां पश्यतां भेजे विमानं दुन्दुलीसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मलाः आनीतानि विमानानि न तेषां युगपत् कुतः श्रवणं समभागेन सर्वेषामिह दृश्यते फलभेदकुतो जातः बभ्रुवन्तु हरिप्रियाः हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वै न तथा माननं कृतं फलभेदस्तदो जातो भजनादभिमानद सप्तरात्रमुपोष्यैव प्रेतेन श्रवणं कृतं मननादि तदा तेन स्थिरचित्ते कृतं वृषम् अदृढं च कथं ज्ञानं प्रमादेन कथं श्रुतं संदिग्धो हि कतो मन्द्रो व्यग्रचित्तो कतो जपः अवैष्णवो कतो देशो हदं श्राद्धमपात्रकम् हदमश्रोत्रिये दानम् अनाचारं हतं कुलं विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषयजश्चैव तदा यां निश्चला मतिः एवमादिकृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवं गोकर्णस्तव गोविन्दो गोलोकं दास्यति स्वयम् एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनाः श्रावणे मासि गोकर्णः कथामूचे तथा पुनः सप्तरात्रवधीं भूयः श्रवणं तै कृतं पुनः कथा समाप्तौ यज्जातं श्रूयतां तच्च नारद विमानैः सह भक्तैश्च हरिराविर्बभूवः जय शब्दा नमः शब्दाः तत्रासन् बहवस्तदा पाञ्चजन्यध्वनिं चक्रे हर्षा तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्य करोत् स्वसदृशं हरिः श्रोतॄणान्यान् घनश्यामन् पीतकौशेयवाससः किरीटिनकुण्डलिनिः तदा चक्रे हरिक्षणात् तद्ग्रामे ये स्थिता जीवा आश्विचाण्डालजातयः विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकं गोपवल्लभं कदा श्रवणद प्रीदो
निर्ययौ भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण सङ्गदाः तदा कृष्णेन ते नीता गोलोकं योगि दुर्लभं यत्र सूर्यस्य सोमस्य सिद्धानां न गतिः कदा तं लोकं हि गतास्ते तु श्रीमद्भागवतश्रवात् भ्रूमोऽत्र ते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथासु सञ्चितं कर्णेन गोकर्णकथाक्षरो ययैः पीतश्च ते गर्भगदाग् भूयः वादाम्बुपर्णशनर्देहचोषणैः तपोभिरुग्रैर्जिरकालसञ्चितैः योगैश्च संयान्ति न तां गतिं वै सप्ताहगाथा श्रवणेन यान्ति याम् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः फडदे चित्रकूटस्थो ब्रह्मानन्दपरिप्लुतः आख्यानमेतत् परमं पवित्रं श्रुतं सकृद्वै विददेह खौखं श्राद्धे प्रयुक्तं पितृतृप्तिमावहेत् नित्यं सुपाठादनुनर्भवं च इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये गोकर्णमोक्षवर्णनं नाम पञ्चमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।